श्रीपरमात्मने नमः अतद् ज्ञानकर्मसन्न्यासयोगो नाम चतुर्दोऽध्यायः श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वानवने स्वानवने प्राह मनुरिक्ष्वा एवं परं परा प्रातं इवं राजशयो विदुः महता योगो नष्ट परन्तपा सहेवाय देद्या योगः प्रोक्तः पुराणतः भक्तो सिमे सता चेति रहस्यं मे अर्जुन उवाच अपरं भवतु जन्म परं जन्मविवस्वतः ततमे दद्विजानीयं तनादौ प्रोक्तवानि श्रीभगवान् बहूनि मेततीतानि चिन्मानि दवचार्जुना तान् तान्यहम्मेत सर्षे सर्वाणि ज्ञं नेत परन्तपा अजोऽपि सञ्ज्ञयात्मा भूतानामीश्वरोऽपि सन् सम्भवामि आत्ममायया यदा यदा हि धर्मस्य ज्ञानेर्भवति भारत अव्युत्तानवधर्मस्य तदा मानं श्रुजाम्यहं परित्राणाय साधूनां विनाशायकजुष्टुतां धर्मसंस्थापनादाय संभवामि युगे युगे जन्म कर्म च वेदिव्यम् एवं योगेर्वितत्वतः यत्वारेहं तु न जन्मा नैति मामेति सोऽजुना वीतराजपयप्रोता मन्मया मा उपाशिता भववोकानतपसा भूतान्मभावमायता